देवी नारायणीयं दशकं 39 सुधा समुद्रो जगतां त्रयाणां छत्री भवन्मञ्जुतरङ्गफेणः सवालुकाशङ्कविचित्ररत्नः सतारकव्योमसमो विभाति तन्मध्यदेशे विमलं मणिद्वीपाख्यं पदं देवी विराजते ते यद्युच्यते संस्मृतिनाशकारी सर्वोत्तरं पावनपावनं च तत्रास्तयो धातुमयो मनोज्ञः सालो महासारमयस्ततश्च एवं च ताम्रादिमया किल अष्टादशातिचित्रा वर्णालसन्ति तैरावृतं ते पदमद्वितीयं विभाति चिन्तामणिसद्मदेवी सन्त्यत्र सस्तम्भसहस्ररम्य शृङ्गारमुक्त्यादि कमण्डपाश्च ब्रह्माण्डकोटिसुखमावसन्तः उपासकास्ते मनुजासुराश्च दैत्याश्च सिद्धाश्च तथेतरे च यदन्ततो यान्ति पदं तदेतत् त्वं मण्डपस्था बहुशक्तियुक्ता शृणोषि देवी कलगीतकानि ज्ञानं विमुक्तिं च ददासि लोकरक्षामजस्रं कुरुषे च देवी मञ्चोऽस्ति चिन्तामणिगेहतस्ते ब्रह्मा हरिरुद्र इहेश्वरश्च पुरा भवन्तस्य सदाशिवस्तु विराजते सत्फलकत्वमाप्तः तस्योपरि श्रीभुवनेश्वरी त्वं सर्वेश वामाङ्गतले निषण्णा चतुर्भुजा भूषणभूषिताङ्गी निर्व्याजकारुण्यवती विभासि प्रतीक्षणं कारयसि त्वमिच्छ ज्ञानक्रियाशक्तिसमन्वितात्र त्रिमूर्तिभिः शक्तिसहस्रयुक्त ब्रह्माण्डसर्गस्थितिसंहृतिश्च सा त्वं हि वाचां मनसोऽप्यगम्य विचित्ररूपासि सदाप्यरूप पुरःसतां सन्निहिता कृपार्द्र सदा मणिद्वीपनिवासिनी च मातर्मदन्तःकरणे निषण्णा विद्यामयं मां कुरु बन्धमुक्तं बन्धं च मोक्षं च ददास्य सक्त दासोऽस्मि ते देवि नमो नमस्ते सुधा सिन्धोर्मध्ये सुरविटपिबाटी परिवृते मणिद्वीपे नीवो उपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।